सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन राजा उत्तमं शासनं तस्य। यदा वार्धक्यं प्राप्तं तदा सः पुत्रम् उक्तवान्, वत्स, त्वं विद्याविनयसम्पन्नः असि, तथापि राज्यस्य उत्तराधिकारित्वं प्राप्तुं तव योग्यता अस्ति किम् इति अहं न जाने। अतः राज्यसीमायां स्थितं महात्मानं दृष्ट्वा तस्य मार्गदर्शनम् अभिप्रायं च प्राप्नुहि इति। अनन्तरदिने एव राजकुमारः तस्य महात्मनः दर्शनाय गतः। महात्मा सर्वं ज्ञात्वा अवदत्, श्वः समग्रं दिनं यावत् अरण्ये उषित्वा प्राप्तम् अनुभवं मां श्रावय इति। राजकुमारः अनन्तरदिने सायङ्कालपर्यन्तम् अरण्ये अवसत्। महात्मना तदीयः अनुभवः पृष्टः। राजकुमारः अवदत्, गजानां घीङ्कारः मया श्रुतः, महावृक्षस्य पतनं दृष्टं, मेघगर्जनं श्रुतं, तडितः दृष्टाः इति। त्वया इतोपि अधिकपक्वता प्राप्तव्या, अग्रिमवर्षे आगच्छ इति अवदत् महात्मा। ततः प्रतिगतः राजकुमारः अनन्तरवर्षे प्रत्यागत्य गुरोः सूचनानुगुणम् अरण्ये दिनं यापयित्वा स्वस्य अनुभवम् अवदत्। मया मूषकं गिलन् सर्पः दृष्टः, मूषकस्य चीत्कारः श्रुतः, स्तन्यं पाययन्ती शृगाली दृष्टा, चिक्रोडस्य चिङ्कारः अपि श्रुतः इति। तव प्रगतिः उत्तमा अस्ति, तथापि राज्यत्वप्राप्तियोग्यता इतोपि न प्राप्ता त्वया। अतः एकवर्षानन्तरं पुनः आगच्छ इति असूचयत् महात्मा। ततः प्रतिगतः राजकुमारः वर्षानन्तरम् आगत्य अरण्ये अवसत्। अरण्यवासानुभवं श्रावयन् सः अवदत्, एतदवसरे मया निर्झरीणां कलकलरवः, मधुमक्षिकाणां झेङ्कारः च श्रुतः, पुष्पाणां सुगन्धः आघ्रातः, अरण्यस्य मौनं परिलक्षितम् इति। साधु, इदानीं त्वं राज्यत्वं प्राप्तुम् अर्हसि, पितरम् एतमेव अंशं वद इति अवदत् महात्मा। प्रासादं प्रत्यागतः राजकुमारः पितरम् अपृच्छत्, का योग्यता मम परीक्षिता इति। पूर्वतने प्रसङ्गद्वये त्वया महाध्वनयः श्रुताः, स्थूलाः विषयाः लक्षिताः च। एतदवसरे तु त्वया सूक्ष्मत्वम् अभिज्ञातं, प्रजानां कष्टानि, शासनस्य सूक्ष्मांशः च येन ज्ञायेरन् सः एव उत्तमः राजा भवितुमर्हति इति। सत्यं ननु सूक्ष्मांशज्ञानमेव जीवनस्य प्रमुखं तत्त्वम्।